प्रातस्मरामि ललितावदनारविन्दं बिम्बाधरं पृथुलमौक्तिकशोभिनासं आकर्णदीर्घनयनं मणिकुण्डलाढ्यं मन्दस्मितं मृगमदोज्ज्वलफालदेशम् प्रातर्भजामि ललिताभुजकल्पवल्लीं रक्ताङ्गुलीयलसदङ्गुलिपल्लवाढ्यां माणिक्यहेमवलयां गदशोभमानां पुण्ड्रेक्षु चापकुसुमेषु श्रीनिर्दधानाम् प्रातर्नमामि ललिताचरणारविन्दं भक्तेष्टदाननिरतं भवसिन्धुपोतं पद्मासनादिसुरनायकपूजनीयं पद्माङ्गुषध्वजसुदर्शनलाञ्छनाढ्यम् प्रातस्तु वे परशिवां ललितां भवानीं त्रय्यन्तवेद्यविभवां करुणानवद्यां विश्वस्य सृष्टिविलयस्थितिहेतुभूतां विश्वेश्वरीं निगमवां मनसातिदूरां प्रातर्वदामि ललिते तव पुण्यनाम कामेश्वरीति कमलेति महेश्वरीति श्रीशाम्भवीति जगतां जननी परेति वाग्देवतेदि वजसा त्रिपुरेश्वरीति यश्लोकपञ्चकमिदं ललिताम्बिकायाः सौभाग्यदं सुललितं पठति प्रभाते तस्मै ददाति ललिता जडिति प्रसन्ना विद्यां श्रियं विमलसौख्यमनन्तकीर्तिम् इति श्रीशङ्करभगवत्पादाचार्यविरचितं श्रीललितापञ्चरत्नस्तोत्रं सम्पूर्णम्।